अथ अष्टमूर्तिस्तुतिः। क्षितिमूर्ते नमस्तुभ्यं जातानि क्षितिकर्मसु मयि तिष्ठन्ति पापानि तानि नाशय शङ्कर। जलमूर्ते नमस्तुभ्यं जातानि जलकर्मसु मयि तिष्ठन्ति पापानि तानि नाशय शङ्कर। वह्निमूर्ते नमस्तुभ्यं जातानि वह्निकर्मसु मयि तिष्ठन्ति पापानि तानि नाशय शङ्कर। वायुमूर्ते नमस्तुभ्यं जातानि स्पर्शकर्मसु मयि तिष्ठन्ति पापानि तानि नाशय शङ्कर। व्योममूर्ते नमस्तुभ्यं जातानि व्योमकर्मसु मयि तिष्ठन्ति पापानि तानि नाशय शङ्कर। चन्द्रमूर्ते नमस्तुभ्यं जातानि स्वान्तकर्मसु मयि तिष्ठन्ति पापानि तानि नाशय शङ्कर। सूर्यमूर्ते नमस्तुभ्यं जातानि दृश्यकर्मसु मयि तिष्ठन्ति पापानि तानि नाशय शङ्कर। यष्टुमूर्ते नमस्तुभ्यं जातानि यम्यकर्मसु मयि तिष्ठन्ति पापानि तानि नाशय शङ्कर। अष्टमूर्ते स्तुतिमिमां यः पठेच्छिवसन्निधौ किल्बिषादखिलान् मुक्तः स्वर्गं मोक्षं च विन्दति।